टङ्कीकपिशाभान् बिभ्रद् बभ्रूनुद्भटकापदकलापान् भस्माले पस्मरे ललाटं वटमूले दृष्टं दृष्टावस्मृतिहारी स्मरन् न्यग्रोदाधुधिकृतधाराधरधीरा ग्रीवा भोगं भोगिकुलाकल्पमनल्पम् मुग्धाकारं मुग्धनिशानाधावतंसं मुग्धे स्मेरं मोहविरामं विमृशामः सा दत्तालोकनयानाव्यसरु कञ्जल्काळीपिङ्गचटाजूटकवत्या प्रौढपस्माद स्मयिता घस्मरशक्त्या चित्रीभूतं चित्कलया मामकमन्तः या रूपे वेदगिरा मे कविमृगे नद्यामौणौ नर्तनशीलालकचूडे आलीनं मे मानसमालीढमनो भूगाढाहङ्काराङ्कुरलाटकृशालौ वैयाकृत्पक्षित् త్రపతి క్లుప్త కటి కాటికా కార్య జ్ఞాన సముద్రానిగ మో CTE ముక్తే మాతా మూలమపారస్య మహిన్నస్జీ ద్వైద్త్రికా జన చిtte మమ భాతి सं कालिमकण्ठं शिखिनेत्रं सिन्दूरोष्टं शुद्धतनुं बद्धपणीन्द्रं बादेशभासुरहासं भवमन्ता चार्दूलत्वाग् वरिवस्ये मुद्रा काचिज्ञानमयीयं मुनिशंसा मोहद्वान्तोत्कर्तन वै कर्तनमूर्तेः आतिं नो नय मूलभुवं चाधिशयाना निहाराम्भोहारसितैरावत गङ्गा पाटीराळीभूतिसुधाधौ तवलक्षं सदृद्राक्षास्रग्धरमुद्राक्षा मनक्षा सन्दं मन्दस्मै गुरुमन्तः घोरापस्मृत्युत्कटपृष्ठे विनिविष्टो यश्चैकोङ्ग्रिस्तत्पृथुलोरुस्थितिरन्यः वस्तुध्यानाधुद्रुतनिष्पन्दशरीरम् शान्तं तेजस्तन्महिमानं समुपासे एतां मा न मम मणिपामादिगुरोर्भ्यक्त्या नित्यं पठति च योजाविमुक्तः अष्टाचत्वारिंशत्सहस्रसमत्वं गत्वा तस्मिन् विलयमुपैत्येव सदन्यः तेजः किञ्चित् काञ्चनटङ्की कपिशाभान् बिभ्रद्ब्रूनुद्भटकापर्तकलापान् भस्मालेपस्मरे ललाटं वटमूले दृष्टं दृष्टावस्मृतिहारी स्मरन् न्यग्रोदाधुधिकृतधाराधरधीरा ग्रीवा भोगं भोगिकुलाकल्पमनल्पम् मुग्धाकारं मुग्धनिशानाधावतंसं मुग्धे मोहविरामं विमृशामः आसा जूटकवत्या। कञ्जल्काळीपिङ्गचटाजूटकवत्या प्रौढपस्माद स्मयिता घस्मरशक्त्या चित्रीभूतं चित्कलया मामकमन्तः या रूपे वेदगिरा मे कविमृग्ये नद्यामौणौ नर्तनशीलालकचूडे आलीनं मे मानसमालीढमनो भूगाढाहङ्काराङ्कुरलाटकृशालौ वैयाकृत्वचित्रपटीक्लुप्तकटिकाटिका कारज्ञानसमुद्रा निगमोक्ते मुक्तेर्माता मूलमपारस्य महिं नश्ची चित्ते मम भाति सं कालिमकण्ठं शिखिनेत्रं सिन्दूरोष्टं शुद्धतनुं बद्धपणीन्द्रं बादेशासुरहासं भा भवमन्ता चार्दूलत्वाग्वाससमीशं वरिवस्ये मुद्रा काचिज्ञानमयीयं मुनिशंसा मोहद्वान्तोत्कर्तन वै कर्तनमूर्तेः आतिं नो मूलभुवं चाधिशयाना निहाराम्भोहारसितैरावत गङ्गा पाटीराळीभूतिसुधाधौ तवलक्षं सदृद्राक्षास्रग्धरमुद्राक्षा मनक्षा सन्दं मन्दस्मै गुरुमन्तः घोरापस्मृत्युत्कटपृष्ठे विनिविष्टो यश्चैकोङ्ग्रिस्तत्पृथुलोरुस्थितिरन्यः वस्तुध्यानादुद्रुतनिष्पन्दशरीरम् शान्तं तेजस्तन्महिमानं समुपासे एतां मा न मम मणिपामादिगुरोर्भ्यक्त्या नित्यं पठति च योजाविमुक्तः अष्टाचत्वारिंशत्सहस्रसमत्वं गत्वा तस्मिन् विलयमुपैत्येव सदन्यः तेजः किञ्चित् काञ्चनटङ्की कपिशाभान् बिभ्रद्ब्रूनुद्भटकापर्दकलापान् भस्मालेपस्मरे ललाटं वटमूले दृष्टं दृष्टावस्मृतिहारि स्मरन् न्यग्रोदाधुधिकृतधाराधरधीरा ग्रीवा भोगं भोगिकुलाकल्पमनल्पम् मुग्धाकारं मुग्धनिशानाधावतंसं मुग्धे स्मेरं मोहविरामं विमृशामः आसा दत्तालोकनयानाव्यसरु कञ्जल्कालीपिङ्गचटाजूटकवत्या प्रौढपस्मारस्मयिता घस्मरशक्त्या चित्रीभूतं चित्कलया मामकमन्तः या रूपे वेद गिरा मे नर्तनशीलालकचूडे आलीनं मे मानसमालीढमनो भूगाढाहङ्काराङ्कुरलाटकृशालौ वैयाकृत्वच्चित् మాతా కారజ్ఞానసముద్రామో ముక్ర్మాతమూలమారశ్యమహీంశీ వైదక్త్రీ కాచన చిత్తే మమ భాతి ूतं सं कालिमकण्ठं शिखिनेत्रं सिन्दूरोष्टं शुद्धतनुं बद्धपणीन्द्रं बादेशासुरहासं भवमन्ता शार्दूलत्वाग्वाससमीशं वरिवस्ये मुद्रा काचिज्ञानमयीयं मुनिशंसा मोहद्वान्तोत्कर्तन वै कर्तनमूर्तेः आतिं नयग्रोधी मूलभुवं चाधिशयाना निहाराम्भोहारसितैरावत गङ्गा पाटीराळीभूतिसुधाधौ तवलक्षं सदृद्राक्षास्रद्धरमुद्राक्षा मनक्षा मन्दं मन्दस्मेरमनादिं गुरुमन्तः घोरापस्मृत्युत्कटपृष्ठे विनिविष्टो यस्यैकोङ्ग्रिस्तत्पृथुलोरुस्थितिरन्यः वस्तुध्यानाधुद्रुतनिष्पन्दशरीरम् शान्तं तेजस्तन्महिमानं समुपासे एतां मानां नवमणिरूपामादिगुरोर्भ्यक्त्या नित्यं पठति च योजाज्यविमुक्तः अष्टाचत्वारिंशत्सहस्रसमत्वम् गत्वा तस्मिन् विलयमुपैत्येव सदन्यः तेजः किञ्चित् काञ्चनटङ्कीकपिशाभान् बिभ्रद्ब्रूनुद्भटकापर्दकलापान् भस्माले पस्मरे ललाटं वटमूले दृष्टं दृष्टावस्मृतिहारि स्मरन् दृ ज्ञग्रोदाधोधिकृतधाराधरधीरा ग्रीवा भोगं भोगिकुलाकल्पमनल्पम् मुग्धाकारं मुग्धनिशानाधावतंसौ मुग्धे स्मेरं मोहविरामं विमृशामः नासा दत्तालोकनयानाव्यसरु कञ्जल्काळीपिङ्गचटाजूटकवत्या प्रौढपस्मारस्मयिता घस्मरशक्त्या चित्रीभूतं चित्कलया मामकमन्तः विद्यारूपे वेद गिरामे कविमृग्ये नद्यामौणौ नर्तनशीलालकचूडे आलीनं मे मानसमालीढमनो भूगाढाहङ्काराङ्कुरलाटकृशानौ क्लुप्तकटिकाटिका। कारज्ञानसमुद्रा निगमो मुक्तेर्माता मूलमपारस्य महिंनश्चि वैदग्त्री काचन चित्ते मम भाति हिन्दूतंसं कालिमकण्ठं शिखिनेत्रं सिन्दूरोष्टं शुद्धतनुं बद्धपणीन्द्रम् दिशभासुरहासं भवमन्त चार्दूलत्वाग्समीशं वरिवस्ये मुद्रा काचित् मुनिशंसा, मोहद्वान्तोत्कर्तन वै कर्तनमूर्तेः आतिं पिञ्जादाशयलग्नामनिशं नो नयग्रोधीं मूलभुवं चाधिशयाना निहाराम्भोहारसितैरावत गङ्गा पाटीराळीभूतिसुधाधौ सदृद्राक्षा स्रग्धरमुद्राक्षामनक्षा सन्दं मन्दस्मै रमणादिं गुरुमन्तः घोरापस्मृत्युत्कटपृष्ठे विनिविष्टो यस्यैकोङ्ग्रिस्तत्पृथुलोरुस्थितिरन्यः वस्तुध्यानादुद्रुतनिष्पन्दशरीरं शान्तं तेजस्तन्महिमानं समुपासे एतां मानां नवमणिरूपामादिगुरोर्भ्यक्त्या नित्यं पठति च योजाविमुक्तः अष्टाचत्वारिंशतिसहस्रसमत्वं गत्वा तस्मिन् विलयमुपैत्येव सदन्यः इति श्रीनवनाथसिद्धिकृतदक्षिणामूर्तिनवरत्नमालिकास्तोत्रं सम्पूर्णम्